सर्वेषां वेदान् विषये अत्र मन्मथ उल्लेखं करोति. अत्र कविसृष्टिः ब्रह्मा सृष्टिः अधिका श्रेष्ठा कविसृष्टिः इति तात्पर्यं वर्तते. अन्य काव्यस्य प्रयोजनं काव्यप्रयोजनं तत्र काव्यं यशसे अर्थकृते व्यवहारमिदे शिवितक्षत्रे सद्यप्रणीकृतये कान्ते कान्तासम्यक् प्रयोपदिष्यति. षट् प्रयोजनानि अत्र मन्मथ अनन्तरं प्रयोगानन्तरं एतत् विश्लेषणमत्र मम्मट करोति. अनन्तरं काव्यस्य हेतुः भक्तिनिपुणतः लोकशास्त्रकाव्यादि अवेक्षणः काव्यमुखशिक्षयाभ्यास इति भवति. तत्र काव्यं कर्तुं विचारयितुं ये जानन्ति तदुपदेशेन तरणे योजनेन च पौनपुन्येन प्रवृत्ति इति त्रयः समुदिता व्यस्ताः तस्य काव्यस्य उद्भवे निर्माणे समुल्लासे च हेतु न तु हेतु. अत्र त्रयाणां हेतूनां तत् मम्मटः एकाग्रीकरणं करोति. अग्रे काव्यस्य स्वरूपं विषये पूर्वव्याख्याने मया पाठितम्. अत्र नाम निर्देशमेव अहं करोमि. तत्र अदौषौ काव्यस्य स्वरूपं वर्तते. अदौषौ शब्दार्थौ सगुणौ